देवाय गुरुदेवताय च नमः हन्ते च हरीशे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शङ्करे च नमः च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च ओम नमः शिवाय नमस्ते शिवाय च भूयाय च नमः कार्याय च वार्याय च नमः प्रकरणाय च उत्तराय च नमः कार्याय च लाभ्याय च नमः श्रेष्ठ्याय च प्रेम्याय च नमः श्रीयत्याय च प्रलाभ्याय च ओम नमः शिवाय नमः हिरण्याय च प्रलक्षाय च नमः त्रिलोकराय च क्षयणाय च नमः प्रत्यय च वस्त्रे च नमः वृत्याय च गुरुत्याय च नमः प्रत्याय च व्यत्याय च नमः काट्याय च लक्ष्मणेशाय च नमः हरयाय च योष्याय च नमः कारुण्याय च जस्वलक्षाय च ओम नमः शिवाय नमो भूयाय च भूयाय